भजन मंत्र एवं स्तोत्रम सुनने के लिए अभी सब्सक्राइब करें हमारे YouTube channel the spiritual inspire को और बेल आइकन पर क्लिक करना बिल्कुल भी ना भूलें। ॐ नमः शिवाय। ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः श्री सदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरांशीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरांशीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्देन्दुशेखरः। नयने मदनं ध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्देन्दुशेखरः। नयने मदनं ध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्देन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरांशीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्देन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरांशीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु। जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरांशीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरांशीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरांशीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत।